सुषोंगविसमेतवहितं नुदायुः ओम अग्निमिले पुरोहितं यज्ञस्य मुहूर्तमूर्तमहोतर्मत्नधातुं सिद्ध्वा उदित्वा भयवस्तुभो सविता प्रापयति सशतमाय कर्मणे अग्नाया ये वितैर्गुणानो हव्यदात्मनि सचिवर्चे सन्नदिविलविष्टयापुहुन्विते संजुरवि स्रवन्तु नः। ॐ वर्णानां रतसङ्गानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ। ॐ शुक्लं ब्रह्मविचारसार परमाद्या जगत्व्यापिनी वीणापुस्तकधारिणीमभयदां जाड्यन्धकारपहा हस्ते स्फटिकमालिकां जदधतीं मा पद्मासने संस्थिता वन्दे तं परमेश्वरी भगवती मा वाक्यप्रदां शारदा मा बुद्धिप्रदा शारदामसत्रिघण्टामन्त्रस्य जन्मऋषि गायत्री छन्द ब्रह्ममय शब्ददेवता घण्ट सर्वदा पूजा परमणि विनियोग ॐ होम जगत घण्टात्मकध्वनि मन्त्रमातं पट स्वाहा घण्ट सर्वदा विविधगरुडाय नमः। ॐ ॐ नमो नमस्ते गरुडध्वजाय सुवर्णवर्ण क्षणविग्रहाय रमा समासादित कौतुकाय विश्वम्बराय अखिलवन्दिताय। ॐ सन्नुतिविधिमन्त्रस्य सिन्धुति पुरुषि गायत्री छन्द वरुण देवता जलाभिमन्त्रण विनियोगं सन्नुदेवीरविष्टयापोहुन्विते संजुरविस्रवन्दनङ्गायै नमः। जमुनायै नमः, गोदावर्यै नमः, ऋग्वेदाय नमः, चतुर्वेदाय नमः, सामवेदाय नमः, अथर्ववेदाय नमः, अपाङ्गपतये वरुणाय नमः। ॐ भूर्भुवस्व वरुणाय नमः, कुसमुद्राय तीर्थनावति चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कुरुक्षेत्रगया गङ्गा प्रवास पुष्करिणी चैतानि पुण्यतीर्थानि पूजाकाले समाचरे। ॐ भूर्भुवस्व पय पृथिव्या पयोषधीश ॐ पय पृथिव्या पयोषधीश पय दिव्यन्तरिके पय धापय स्तुतिगुरुन्दोयमदधिग्रावणकर्षणवादिनो सुराविनो मुखग्रवणयं सीतारिषदम्। ॐ तेजोऽसि शुक्रमस्य मृतमसि धामनवासि प्रदेवानगमनादिष्टदेवजनमधुवाप्रत्युन्मधुकिरन्ति सन्तुषदि त्वमङ्गप्रसन्द विश्वविश्वमर्त्रवाहनस्तवडतन्द्रभवितिव चैकदं दैवय वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ कात्यायनी च विद्महे कन्याकुमार च धीमहि तन्नो दुर्गा प्रचोदयात्। दिवाकरै प्रभाकरै तन्नो सूर्य प्रचोदयात्। ॐ पञ्चनद्य सरस्वतीमपि जन्ति सरस्वती सदा ॐ आपोष्टमया भुवितनुदाप्नो हिरण्यचिकित्सितु शिव त्वमरसतस्य वाजिनुसिद्रवमातरं तस्मान्मामेव विश्ववियाजिनो तापयन यथाचन। ॐ एतदगन्धपुष्पेयाहारसुप्तये नमः। ॐ प्रकृतये नमः, कुर्माय नमः, नमः, पृथिव्यै नमः, मण्डुकाय नमः, कलाग्निद्राय नमः। ॐ वसुदेव मङ्गलभासिजस्य परिसायिनि पूजार्थदेवी स्थानं गृहाणार्घ्यदहित्रिवे। ॐ तीक्ष्णदर्शनमाकाय कल्पान्तदहनोपम भैरवाय नमस्तुभ्यमनुयार्तुमहर्षि। ॐ आत्मासन कमलासनाय नमः। ॐ स्वस्त्र्यासनमन्त्रस्य मेरुविष्णुलुत्मसुकुर्मदेवतानन्दिजं पृथिव्यक्तिं त्रिपुरासनं सुतविनियोगम्। ॐ पुथित्वा दुर्गादिवित्तमिष्णादृतात्तन्द्रमानित्यपवित्रमासन गुरु। ॐ अपसर्वन्दुति भूता जिभूता भूमिसुजिता जिभूता विघ्नकर्ता रसेन सुतु शिवामया राज्यदविदासस्य बेतालासु सर्वे सर्वे पूजा करम करोम्यहम्। ॐ वामे गुरुभ्यो नमः, परमगुरुभ्यो नमः, परातुरुभ्यो नमः, परमेश्वरुभ्यो नमः, दक्षिणगणेशाय नमः, दुर्गाय नमः, पृष्ठक्षेत्रपालाय ऊर्ध्वे ब्रह्मण नमः, धनन्ताय नमः। ॐ भूर्भुवस्व नमः, सुदर्शनस्त्राय वटं सुदर्शनम आरुण सूर्यकोटि समप्रभम् अज्ञानान्दस्य देव विष्णुमार्गप्रदर्शयम्। ॐ ऐन्द्रिसमुद्राय नमः चक्राय स्वाहा, आग्नेयसमुद्राय नमः चक्राय स्वाहा, जाम्यसमुद्राय नमः चक्राय स्वाहा, नैऋत्यसमुद्राय नमः चक्राय स्वाहा, वारुणसमुद्राय नमः चक्राय स्वाहा, वायुसमुद्राय नमः चक्राय स्वाहा, कौरसमुद्राय नमः चक्राय स्वाहा, ঐশানमुद्राय नमः चक्राय स्वाहा, ऊर्ध्वमुद्राय स्वाहा, ऊर्ध्वमुद्राय स्वाहा। ॐ पूर्वेन्द्राय नमः, ॐ अग्नये नमः, ॐ जमाय नमः, ॐ निरुत्तये नमः, ॐ वरुणाय नमः, ॐ वायव्ये नमः, ॐ कुबेराय नमः, ॐ ईशानाय नमः, ॐ ब्रह्मणे नमः, ओम अनन्ताय नमः। ओम इन्द्रमां पातु पूर्वी अग्निदेवता जाम्यं जमं सदा पातु नरुतं नरुत प्रभु पश्चिमे वरुण पातु वायुवे वायुदेवता उत्तरदन्द पातु ऐशनमेश्वरं प्रभुर्देवी पितामह पातु धनदेवी सदा एवं दशदिश रक्षां कुर्वन्तु देवता गणदेवायुत्वात्मा वयन्तु विष्णुवे वज्रमरक्षस्व। ओम पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्पदमोवे पुष्पदया विकिन्ने च हुं पट स्वाहा। ओम झिल्ली झर्झरिका मृदङ्ग पटवो बेरी च शङ्खध्वनि बिना तुमरु अनकस्य बणवो घण्टारव घर घरी तालकाळ दुम्बी विचडम्बरो डड्का च वंशी ध्वनि एते वाद्यगणा सुघोषसहिता कुर्वन्तु ते मङ्गलम्। ओम गङ्गा गोपति गोमति गणपति गोविन्द गोवर्धन गीता गोमय वरदगिरि सुता गङ्गाधर गौतमं गायत्री गरुड गदाधर गया गम्भीर गोदावरी गन्धर्व ग्रह गोपकुलगणा कुर्वन्तु ते मङ्गलम्। सावित्री सत्यभामा हिमगिरितनयारुन्धति नमो माता लोपामुद्रा सुभद्रमरति कमला रेवती रुक्मिणी च रम्भामेना यशोदा सुरपुरवनिता जानकी बाणपुत्री सर्वे सौभाग्यवत्य सकल गुणयुता कुर्वन्तु ते मङ्गलम्। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं पुण्डरीकाक्ष मङ्गलं गरुडध्वजं माधव माधव विष्णु माधव माधवरि स्मरन्ति साधव नित्यं सर्वकार्येषु माधवम्। ओम पूर्वस्व जलत घृतबन्ध खण्ड दीपाय कृष्णपथाग्नि नमः दीपाग्नि नमो दीपाग्नि गन्धोर नमो दीपाग्नि पुष्पाणि भूषणम्। ओम दीपं ज्योति परम ब्रह्म दीपं ज्योति जनार्दन दीपं ज्योति हरदे पापं पूजा दीपं नमस्तुते। शुभं करतु कल्याणमार्ग्यं सुख सम्पदां शत्रुबुद्धिविनाशाय पूजा दीपं नमस्तुते। ओम नमो गणेशाय नमस्तु। सुमुख चकदन्तस्य कपिलगजकर्णक लम्बोदरस्य विकट विघ्ननाश विनायक धूम्रकेतुगणाधिक्य भालचन्द्र गजानन ददशैतानि नामानि यो पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे तथा संग्रामे संकटे चैव विघ्नं तस्य न जायते। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेषां स्वस्ति भवतु सर्वेषां पूर्णमस्तु सर्वेषां शान्तिः भवतु सर्वेषां मङ्गलं भवतु। नमस्ते सर्वमङ्गलमाङ्गल्ये वरेण्यवरदं सुवर्णारायण नमस्कृत्यं सर्वकर्माणि कर्तव्यैः विद्यार्थदितं पूजितसुरासुरी सर्वविघ्नविनाशगणाधिपतये नमः। ओम सिद्धिबुद्धि सहिताय सनन्द महागणाधिपतये नमः। वाणीहिरण्यगर्भाभ्यं नमः। लक्ष्मीनारायणाभ्यं नमः। उमामहेश्वराभ्यं नमः। सचिपुरन्दराभ्यं नमः। मातृपितृचरणकमलेभ्यो नमः। कुलदेवताभ्यो नमः। इष्टदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सूर्यादिग्रहेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवीभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। प्रधानदेवता प्रभु श्री नारायणाय नमः। ओम लाभते संजयते कृतते पराजयो जेषामिन्द्रस्यां हृदयस्तु जनार्दनः। ओम भूरचित्रस्य विश्वोधाय विश्वस्य भुवनस्य धतिं पृथिवीदच्चं पृथिवीयं पृथिवीमायं मानसुकीर्तनमानायुष्मान कुसुमान सदृशद्रवाविनपदि हविसुन्दसुमित्वावामये। ओम धान्यमच्युतनुदेवान्धनुदेवतिनुवाजिज्ञानम् आदिरकलसमहत्वाविसिन्धुव पुनरुर्धनुवसुसान सत्रकृतनमामितात्रिः। ओम वरुणसदमनमसि वरुणसुम्भ सजन वरुणसुरुद्रमासि वरुणसुरुद्रमासिदहं हिरण्यगर्भसमूर्तताग्रिभूतसदात्मकपतिरिक्वात्निं सदाधारं पृथिवीतम कस्मिन् वायो हि सविधिमम्। ओम ओम भूर्वस्वदावसि पर्वदातादिविसुरापुरा मनोनायं सतंगदामनि सप्त च। ओम जापलिनि जाफलपुष्पे च पुष्पिनि बृहत्प्रभु। ओम नमः पर्णाय च पर्णसदाय च नमो द्रोणाय च विघ्नते च नमाकिदते च प्रखिदते च यस्कुरधनस्सर्वसुभो नमो देवादेवानां हृदिभ्यो नमः। ओम जापलिनि जाफलपुष्पे च पुष्पिनि बृहत्प्रभु च दश गन्धद्वारमुद्राधर्सरितवरसनं करिषिणीम् ईश्वरी सर्वभूतानां तमिहोपवेश्रियम्। ओम सिन्दुरिव ब्राह्मणे जोना स्वातब्रह्म्य प्रत्येन्दुगः ऋतसर्वसंवादिकाशं दिपुण्यमानम्। ओम भूर्वस्वः ओम गन्धद्वारमुद्राधर्सनितकृष्णं करिषिणीं श्री सर्वभूतानां तमिहोपवेश्रियं श्रीचतुर्घमिजपत्नवहोरात्रवसंमित्राणि सर्वलोकमयीशानम्। ओम काण्डातण्डपरोहन्ति परुषपुरुषस्वरीवान् सहस्रतेन च बदरी कण्डकीकार्ये सर्वशत्रुभयङ्करी बदरी वर्धनित्यमायि प्रज्ञाजसुबलम्। ओम कलशस्य मुखे रुद्र कण्ठे विष्णु प्रकर्तितम् अधसुर्मामदेहमातृणाश्रुतां कुकुच्च सागर सप्त सप्तदीपास्यमिदिनीम् उदरे सर्वतीर्थानि चिन्तयित्वा प्रविष्टांस्तिमित्रो भव। ओम गणानां त्वा गणपतिं हवामहे प्रियणां त्वा प्रीतिवामहे निधीनां त्रिद्वामहे विष्णुं गणपतये नमः। गणपति आवाहयामि गणपति अत्र आगच्छ। ओम ऋषो वरुणसुतमनसुरुणसुकुम सर्जनसुरुद्रमनसुरुद्रमनसुरुद्रास वरुणाय नमः। वरुणमावयामि वरुणोत्तरागच्छ। ओम आत्मसंदर्शवर्तमान निवेशेन वर्तमतं दैरण्यमेन सवितनो जातु गुणनवसादित्यनवरेभ्यो नमः नवग्रहान् मोयामि नवग्रहेभ्योऽत्रागच्छत ओम त्रातारविन्दं वैतारविन्दं हवे वसवसनमन्द्रं भयामि शुक्रं पुरोहितं सुस्तुमाराजेन्द्रादि दिगबलभ्यो नमः दिगबलमा भयामि दिगपालभ्योऽत्रागच्छत ओम जतो ग्रामे जतोरण्ये जतो वायं जतीन्द्रिये जतेन शुक्रमाभयमिदं त्रवदामि भगवती ग्रामदेवतीमं गुढ्याणि दिव्यै नमः गुढ्याणि दिव्यै मलाभयामि गुढ्याणि दिव्योऽत्रागच्छ याः गच्छत यः तिष्ठतोऽत्राधिष्ठन कुरुत्वमतपूजागुणितावाहनं संस्थापन सन्निधान सनिरोधन सकलीकरण बण्डन हृदयाय नमः शिरसि स्वासिका विष्णुवतम नेत्राय हुं संकृतपुष्टाय वस्त्राय घटं ओं मनोजमाजस्य बृहस्पति यज्ञमिमं यज्ञं समुदाहत विश्वदेवा समाजयन्तं प्रतिष्ठम् ओम एकदन्ताय नमः वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम एकदन्ताय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम एकदन्ताय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम भूष गणपतिरत्र पञ्चदेवताभ्यो प्रणसुतिष्ठ भव सुप्रसन्नवरदो भव अत्र मण्डले आसनं नमः अत्र मण्डले परासनं नमः पादयो पाद्यं नमः हस्तयो स्वाहा अर्घ्य आचमनं सदाः हृदि गन्धोर्नमः मुद्रे पुष्पाणि भूषुडहं मद्यार्थ सर्वर्तनार्थ पुष्पाणि भूषुड पुष्पकरभगं स्वाहा धूपं स्वाङ्गमनस्पतर सुवर्णमण्डायुं सर्वत्र निराप सर्वयन्त्र शुचिः दीपय पृथिवीहतां दीपार्थे आचमनम स्वधां नैवेद्य संस्कृत्य ओम वीक्षणं प्रोक्षणं अवगुण्ठन धेनुमुद्रां प्रतिवृत्य महामुद्रा प्रमिगृणानि ओम धर्माय नमः ज्ञानाय नमः वैराग्य नमः विष्णु नमः ब्रह्मणे नमः लक्ष्मी नमः ओम गणानां त्वा गणपतिं हवामहि प्रणं तं प्रतिवामहि निधिनां त्वा सोममः अमृतप्रसन्नमसि स्वाहा ओम प्रणय स्वाहा अपनाय स्वाहा व्यनय स्वाहा उदनय स्वाहा समनय स्वाहा अमृतप्रसन्नमसि स्वाहा ओम विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्दिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते ओम आयुर्देहि सुदेहि श्रियं देहि त्वमेव च पुत्रपौत्रपौत्रं च देहि मे गणनायकं जस्वलं निशिता मेघां सिन्धुसागरविनोगां कुखौ समुद्रा सत्तारोः तस्मिन् नमः ओम सूर्य सुमंगाराज्ञ जीव शुक्राकिलाहवं केतुरे देव्रयचन्दु मरवायु नमोत्तमम् इन्द्राग्निजमनद्वित्य वरुणधनाधिपं शङ्करपद्मनिशरन्तु पान्तु सर्वदा ओम स्थानेश्वरी नमस्तुभ्यं रूपशक्यप्रदायिनीं स्थानकामा प्रदेवी सदा मङ्गलकारिणी गणपति अत्र सर्वदा नमः कुसुमाञ्जलि समर्पयामि निवेदयामि निवेदयामि नमस्करोमि नमो नमः ओम पूर्णासा पूर्णसङ्गासा पूर्णचैव मनोरथा पूर्णकुम्भ प्रसादेन पूजा मे पूर्णतां व्रजेत् ओम भूर्भुवस्सु विष्णुमन्दिरं गो ब्रह्मणि शुभं भवतु राज्यपदानं शान्ति होतु विष्णु पुण्याय मुदुरसुपुत्र विनागणपति श्रमं सपरिवार सर्वदा सुरत्य शुभमाङ्गल्य प्रदर्शय नारायण देवस्य चरणारविन्दाश्रीवादमूर्तनारायण पूजा परमणु कर्मारम्भ क्रियते एकादशफलदा भवन्तु शुभं भवतु शुभानि सम्भवन्तु ओम विष्णु। सरस्वती नर्मदे सिन्धु कावेरी जल सिंचन्ति कुरु कुरु व्यत्रवयांगा प्रभास पुष्करिणी च एतानि पुण्यस्थानेन पूजा संकल्पकाले भवन्ति। ओम विष्णु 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 शुक्लाम्बरधरं विष्णु शशिवर्ण चतुर्भुज प्रसन्नवदं ध्येत् सर्वविघ्न प्रशान्तये शृणुते सकल कल्याणं भागमुत्र जायते पुरुषोत्तमं नित्यं वदामि शृणु हरिशङ्खचक्रदा पाणिधरकनुडियाच्युत गोविन्द पुण्डरीकाक्ष रक्षमा शरणागत विष्णु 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 अद्य पुण्यानि विशिष्ट भूप्रदेशं मासतममासि पुरुषोत्तममासस्य श्रवणमासि शुक्लपक्षे अद्य पूर्णिमयं महाशुभ पुण्यतिथौ अद्य होमवासुरीः श्रवणनामधेयनक्षेत्रे कर्कटराशि मकर चन्द्रवती एवं यथास्थानोचित होमादिग्रह जुगलग्न करण मुहूर्तकान्तिकेषु एवं गुणविधि विष्णु विशिष्टायं शुभ पुण्यतिथौ मुदुगुल सुगोत्र चतुर्वेद वेदान्तपत्र विनारायणपति शरवणं मम मया नारायणदेवस्य चरणान्ताश्रीवादनुकुम्बा प्रत्यर्थिः। चतुचक्र विशिष्ट नूतन दान पूजा कर्मण कर्म संकल्प अहं करिष्ये तथा च सन्ति होम कर्मण कर्म संकल्प अहं करिष्ये कुर्वयम् अस्मिन् संकल्पितात् कर्मणि फलं सिद्धे सन्तु श्री संकल्पमस्तु जागृतमत देवी तीर्थान् युत्रेकम तन्मे मनः शिव संकल्पमस्तु संकल्पितात् कर्मणि फलं सिद्धे सन्तु अस्तु शिव संकल्प। नमो ब्रह्मण्य देवाय ब्राह्मण हिताय च जगद्हिताय कृष्णाय गोविन्दाय नमो नमः। साटोपे मणिमण्डपर सकला लावण्य लीलामयं करुणानन्द महोदधि विजयते कैवल्यदाता हरिः। ओं नमो नारायणाय धेनु विष्णुं समर्पयामि नमस्करोमि नमो नमः। ॐ गुरुवस्वहं पीठशक्तिदेवताभ्यो नमः। पीठदेवताभ्यो नमः। नमः पुष्पाणि श्री नारायण मन्त्रस्य प्रदाप्त श्री गायत्री छन्द प्रभु नारायण देवता नारायण पूजा कर्मणि नियोगः। ओम नमो नारायणाय नमो नमो नारायणाय नमो नारायणाय मबाभयामि नमो नारायणाय यत्रागच्छ यागच्छ यतिष्ठतराधिष्ठितं मतपूजा बाहुनं संस्थापक सन्निधान संयोजन सकलिगमन हृदयानि चलनेत्रायुरदृष्टाभिमस्त्राय ओम भूर्भुवस्व मनोर्मगस्य बृहस्पति जगन्मयं समुदाहतं समादयन्तं प्रतिष्ठं। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायण नारायणाय प्रणस्तुत प्रसन्न वरदो। ओम नमो नारायणाय यत्र मण्डले आसनं नमः। नारायणाय यत्र मण्डले परासनं नमः। नारायणाय यत्र मण्डले पादयोतद्यं नमः। श्रीहं स्वाहा हरिः आचमनो सदा। नारायणाय हृदयं नमः। नारायणाय महे पुष्पाणि षोडहं मयात सर्वतनार्थ पुष्पाणि षोडहं। सर्वत्र मिलाप सर्वयंत्र शुचि दीपयोपति बृहतां निवार्थ पुष्पं नमः। निवार्थे आचमनं स्वधां। ॐ वीक्षणं प्रोक्षणं ताडनं अवगुण्ठनं धेनुमुद्रां प्रतिकृत्य महामुद्रा प्रमाणानि धर्माय नमः। जनाय नमो विरागिणो समर्मण नमः। लक्ष्मी नमः। ॐ नमो नारायणाय नमो नारायणाय नमो नारायणाय ध्यानं तर्किं विष्णु समर्पयामि तथा स्वाहा रणाय स्वाहा पनय स्वाहा विनय सूदनय स्वाहा समनय स्वमृत प्रसन्नमसि स्वाहा। ओम देह सदा सवितुमण्डल मध्यवर्ती नारायण सरसितासन संविष्णुं केयूरवान मकर कुण्डलवान किरीट्यारि हिरण्मय संगचक्रं। ओम नमो नारायणाय देह पुष्पं समर्पयामि निवेदयामि नमस्करोमि नमो नमः।